प्रातरग्निम् प्रातरिन्द्रगुम् हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगम् पूषणम् ब्रह्मणस्पतिम् प्रातः सोममुत रुद्रगुम् हुवेम प्रातर्जितम् भगमुग्रगुम् हुवेम वयम् पुत्रमदितेर्यो विधर्ता आर्द्रश्चिद्यम् मन्यमानस्तुरश्चिद्राजाचिद्यम् भगम् भक्षीत्याह भगप्रणेतर्भगसत्यराधो भगेमाम् धियमुदवददन्नः भगप्रणो जनय गोभिरश्वैर्भगप्रणभिर्नवन्तस्याम उतेदानीम् भगवन्तस्यामोत प्रवित्व उत मध्ये अह्नाम् उतोदितामघवन् सूर्यस्य वयम् देवानागुम् सुमतौ स्याम भग एव भगवागुम् अस्तु देवास्तेन वयम् भगवन्तः स्याम तम् त्वा भग सर्व इज्यो हवीमि स नो भगपुरयेता भवेह समध्वरा योषसो नमम् तदधिक्रावेव शुचये पदाय अर्वाचीनम् वसुविदम् भगन्नो रथमिवाश्वावाजिन आवहन्तु अश्वावतेर्गोमतेर्न उषासो वीरवतेः सदमुच्छन्तु भद्राः घृतम् दुहाना विश्वतः प्रपीना यूयम् पात स्वस्तिभिः सदा नः यो मा आग्ने भागिनगुम् सन्तमथा भागम् चिकीर्षति अभागमग्ने तम् कुरु मामग्ने भागिनम् कुरु।